नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। मायाकल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। ज्ञाननिवर्त्यत्वान्यथानुपपत्ति प्रकरणे कश्चिदंशः अस्माभिः दृष्टः आसीत्। सिद्धान्तस्य निरूपणं च आरब्धमासीत्। तत्र यत्र ज्ञानस्य अधिष्ठान प्रमात्वेन निवर्तकत्वं तत्र निवर्त्यस्य मिथ्यात्वम् इति अद्वैतिनां सिद्धान्तः। तत्र ज्ञानस्य अधिष्ठान प्रमात्वेन रूपेण निवर्तकता केन प्रमाणेन अवगम्यते इति पूर्वपक्षिणा पृष्टमासीत्। यतो हि तरति शोकमात्मवित् इत्याद्याः श्रुतयः प्रपंचस्य ब्रह्मज्ञान निवर्त्यत्वं बोधयन्ति, ब्रह्मसाक्षात्कारस्य प्रपंच निवर्तकत्वं बोधयन्ति, किन्तु निवर्तकतावच्छेदकं रूपं किम् इति श्रुतयस्तु न बोधयन्ति। अतः पूर्वपक्षिणा बहूनि स्थलानि तादृशानि प्रदर्शितानि यत्र ज्ञानस्य निवर्तकता वर्तते, निवर्त्यस्य तु सत्यत्वमेव वर्तते। तर्हि तेषु कश्चित् प्रकारः प्रकृतेऽपि अनुस्रियते चेत् सत्योऽपि प्रपञ्चः शास्त्रप्रामाण्यात् निवर्त्यताम् इति पूर्वपक्षिणाम् आशयः अस्ति। तत्र सिद्धान्तिना प्रत्येकम् उदाहरणं विमृष्टं। यथा प्रतियोगित्वेन ज्ञानस्य निवर्तकता वर्तते, ज्ञानस्य प्रागभाव निवर्तकता प्रतियोगित्वेन रूपेण वर्तते, तद्वत् प्रकृतेन वक्तुं शक्यते। फलत्वेन ज्ञानस्य निवर्तकता प्रकृते वक्तुं न शक्यते। गरुडध्यानं तु उदाहरणमेव न भवति इत्यादि रूपेण सर्वेषु उदाहरणेषु निवर्तकतावच्छेदकं यत् रूपं निर्णीतम् अस्ति तत् प्रकृते न संभवति इति वक्तुं सिद्धान्तिनां प्रयासश्चलति। तत्र अन्तिमम् एकं स्थलम् अवशिष्टमस्ति। तत्र किमागतम् अन्ततो गत्वा इत्युक्ते ब्रह्मसाक्षात्कारस्यापि सेतुदर्शनवत् विहितक्रियात्वेन रूपेण निवर्तकता भवतु इति प्रश्नः। तत्र सिद्धान्तिभिः समाधानम् उच्यते। ज्ञानस्य विधेयत्वं नास्ति, ज्ञाने विधिः आकरेषु निराकृतः, तस्मात् ब्रह्मज्ञानस्य निवर्तकता विहितत्वात् इति वक्तुं न शक्यते। एतावत्पर्यन्तं गतपाठे अस्माभिः दृष्टम्। एतदुपरि एका शङ्का, तर्हि सेतुदर्शने कथम्? सेतुं दृष्ट्वा समुद्रस्य ब्रह्महत्यां व्यपोहति इति वर्तते। सेतुदर्शनस्य पापनिवर्तकत्वं वर्तते, सेतुदर्शने पापनिवर्तकता वर्तते, निवर्तकतावच्छेदकं विहितक्रियात्वमिति उक्तं किल। भवता उच्यते ज्ञाने विधिर्न संभवति, ज्ञानस्य विधेयत्वं नास्ति, तर्हि सेतुदर्शनं विहितक्रियात्वेन रूपेण निवर्तकम् इति कथं वक्तुं शक्यते? सेतुदर्शने कथं?
ज्ञाने विधिर्नास्ति चेत् सेतुदर्शनम् अपि ज्ञानरूपमेव किल, तर्हि सेतुदर्शने अपि विधिर्न स्यात् इति एकः आक्षेपः अवशिष्टः। तस्य समाधानं सिद्धान्तिना उच्यते केवलस्य सेतुदर्शनस्य विधेयत्वं नैव स्वीकर्तुं शक्यते। पूर्वोक्तरीत्या ज्ञाने विधिर्नास्ति इत्यतः सेतुदर्शने अपि विधेयत्वं नास्ति, किन्तु प्रकृते केवलस्य सेतुदर्शनस्य पापनिवर्तकत्वम् इति स्मृते आयो नास्ति। क्रिया विशिष्टस्य सेतुदर्शनस्य पापनिवर्तकत्वं वर्तते। क्रियायाः विशेषणीभूतायाः विधेयत्वम् अस्ति इति कृत्वा तादृश विशेषण विशिष्टस्य सेतुदर्शनस्यापि विधेयत्वं भवितुम् अर्हति। केवलस्य सेतुदर्शनस्य ज्ञानरूपत्वात् विधेयत्वं नास्ति चेदपि विशिष्टाकारेण तस्यैव सेतुदर्शनस्य विधेयत्वं भवितुम् अर्हति। पराशरस्मृतौ इदं विस्तरेण आलोचितं वर्तते। पश्यन्तु, तत्रत्याः श्लोकाः मया न ज्ञायन्ते, किन्तु सिद्धिकारैः अर्थतः अनुवादः कृतः। किं कृत्वा ब्रह्महत्यां व्यपोहति इति। केवलस्य सेतुदर्शनस्य ब्रह्महत्या निवर्तकत्वं, ब्रह्महत्याजन्य पापनिवर्तकत्वम् इत्युक्ते पूर्वोक्तरीत्या तत्रत्यानां म्लेच्छानामपि पापनिवृत्तिः स्यात्। अतः तथा न स्वीकर्तव्यम् अस्ति। सेतुदर्शनं यत्किञ्चित् क्रियाकलाप विशिष्टं, तर्हि विशेषणस्य विधेयत्वम् अस्ति चेत् तादृश विधेय विशेषण विशिष्टस्य सेतुदर्शनस्यापि विधेयत्वं सम्भवति। तत्र किं कर्तव्यम् इत्युक्ते येन ब्रह्महत्या कृता वर्तते तस्य प्रथमतः मनसि इच्छा भवेत् यत् मया दोषः कृतः, तस्य प्रायश्चित्तं स्वीकर्तुम् अहम् इच्छामि। बलात् कश्चित् प्रायश्चित्तं कारयेत् चेत् पापाद् मोक्षो नास्ति। तस्य स्वस्य इच्छा भवेत् यत् मया अनुचितम् आचरितं वर्तते, अतः प्रायश्चित्तं करोमि। तर्हि तेन प्रथमतः किं कर्तव्यं? धर्मशास्त्रविदां सभा एका आयोजनीया। सभाम् आयोज्य तत्र विदुषां पुरतः स्वकीयः अपराधः उद्घोषणीयः। मया अमुकः दोषः आचरितो वर्तते, तत्प्रयुक्तं पापं मयि वर्तते, तत्पाप परिहारार्थम् अहं प्रायश्चित्तं कर्तुम् इच्छामि, कृपया अनुज्ञा दीयताम् इति परिषदि उद्घोषणं कर्तव्यम्। तत्पश्चात् दूरदेशः गन्तव्यः इत्युक्ते तत्रैव कश्चित् सेतुर्वर्तते चेत् तादृशं सेतुं दृष्ट्वा ब्रह्महत्या न अपगच्छति, ब्रह्महत्या प्रयुक्तं पापं न अपगच्छति। तत्र व्रतकलापादिकमपि वर्तते। किमस्ति तत्र? कानिचित् विशेषणानि सिद्धिकारैरुक्तानि। छत्रपादुकादिवर्जन पुरस्सरं दूरदेशं प्रति गन्तव्यम्। तत्रापि भिक्षाटनं कृत्वैव भोजनं कर्तव्यम्। भूमौ एव निद्रा कर्तव्या। एतादृश क्रियाकलाप विशिष्टं यत् सेतुदर्शनं तदेव ब्रह्महत्या प्रयुक्त पापस्य निवारकम्। अतः विशेषणस्य क्रियारूपत्वात्, विशेषणस्य क्रियारूपत्वात्, क्रियायाश्च विधातुं शक्यत्वात्, क्रियायां विधेयत्वं सम्भवति इति कृत्वा विशेषणस्य विधेयत्वे तादृश विशेषण विशिष्टस्य सेतुदर्शनस्यापि विधेयत्वं भवति। केवलस्य सेतुदर्शनस्य ज्ञानरूपत्वात् तत्र विधेयत्वं नास्ति चेदपि क्रियाविशिष्टस्य सेतुदर्शनस्य विधेयत्वम् अस्ति। अतः सेतुदर्शनं विधीयते इति सम्यक्। आत्मदर्शने तादृशः कः विशेषणीभूतः अंशः योजितः सः यः विधातुं शक्येत?
कर्म इति केचित् समुच्चयवादिनः वदेयुः कर्म समुच्चितम् एव ज्ञानम् अपेक्षितम् इति, किन्तु भगवत्पादैः विस्तरेण तत्र तत्र ज्ञानकर्म समुच्चयस्य खण्डनं कृतम् अस्ति। कर्म तु चित्तशुद्ध्यर्थम् अपेक्षितं, चित्तं शुद्धं चेदेव ब्रह्मज्ञानयोग्यता सम्पद्यते। आरुरुक्षोर्मुनेर्योगं कर्म कारणमुच्यते, योगारूढस्य तस्यैव शमः कारणमुच्यते इति गीतायां भगवता श्रीकृष्णेनापि उक्तं। भगवत्पादैः गीताभाष्ये तैत्तरीय उपनिषद्भाष्ये विस्तरेण समुच्चयवादस्य निराकरणं कृतम्। अतः केवलं ज्ञानं मोक्षसाधनं, कर्म समुच्चितं ज्ञानं मोक्षसाधनम् इति यदि अभविष्यत् तर्हि कर्मणः विधेयत्वम् अस्ति इति कृत्वा तद्विशिष्टस्य ज्ञानस्यापि विहितक्रियात्वेन रूपेण निवर्तकत्वं वक्तुं शक्येत। किन्तु कर्म समुच्चयः निराकृतः सिद्धिकारैरपि तृतीये परिच्छेदे यत्र ज्ञानसाधनानि निरूप्यन्ते तत्र ज्ञानकर्म समुच्चयस्य निराकरणं करिष्यते। प्रस्थानत्रये आकरग्रन्थेषु विस्तरेण निराकरणं कृतमेव, इहापि सिद्धिकारैः समुच्चयः खण्ड्यते। किञ्च तत्र एकः न्यायः अपि अस्ति, यस्तु अस्माकं गोष्ठ्यां वक्तुं शक्यते, परेषां कृते तु सः साधनीयः, किन्तु युक्तिः स्मर्तुं योग्या एव। बन्धस्य यदि अज्ञानमात्रप्रयुक्तत्वं वर्तते तर्हि मोक्षः ज्ञानैकसाध्यो भविष्यति। बन्धस्य कारणं यदि अज्ञानं केवलं तर्हि मोक्षस्य साधनं ज्ञानं केवलं, तत्र विधेयं विशेषणं किमपि न योजनीयम् इति सिद्धिकाराः इहैव सूचयन्ति। तर्हि अधुना अस्माभिः किं चिन्तनीयमस्ति? प्रश्नः कः आसीत्? सेतुदर्शने कथं सेतुदर्शनस्य विधेयत्वमस्ति, आत्मज्ञानस्य विधेयत्वं नास्ति, किं तयोर्वैलक्षण्यम् इति बोधनीयं। तत् मया संक्षेपेण उक्तम्। इदानीं पङ्क्तिशः समन्वयं कुर्मः। पूर्वतनं वाक्यं किञ्चित् पठित्वा अद्यतनं वाक्यं पठामि। गरुडध्यानं तु न प्रत्युदाहरणं, ध्यानस्य रागादेरिव ज्ञानत्व अनभ्युपगमात्, ज्ञानस्य इच्छा अनधीनत्वेन तदधीन ध्यानापेक्षया वैलक्षण्यात् स्पष्टं चैतदाकरे, ज्ञानत्वेपि तस्य सेतुदर्शनपक्षान्नातिरेकः शास्त्रविहितत्वाविशेषात् केवलं सेत्वादिदर्शनवत् इदमद्यारभ्यते, केवलं सेत्वादिदर्शनवत् विहितक्रियात्वम् अवशिष्यते, तच्च न संभवति ज्ञानस्य कर्तुम् अकर्तुम् अशक्यत्वेन विधेयत्व अयोगात्। विस्तरेण च ज्ञाने विधिः आकरेषु निराकृतः, निराकरिष्यते च इहापि। सेतुदर्शने कथम् इति प्रश्नः। सेतुदर्शने कथम् इति चेत् विशिष्टाकारेण विधेयत्वोपपत्तेः, क्रिया विधेय क्रिया विशिष्टस्य सेतुदर्शनस्य विधेयत्वम् उपपद्यते। केवलस्य सेतुदर्शनस्य विधेयत्वं नास्ति चेदपि विशिष्टाकारेण सेतुदर्शनस्य विधेयत्वम् उपपद्यते। तदेव अग्रे कासुचित् पङ्क्तिषु निरूप्यते। न हि सेतुदर्शनमात्रस्य दुरितनाशकत्वं, केवलस्य सेतुदर्शनस्य दुरितनाशकत्वं नास्ति। सेतुदर्शनमात्रस्य दुरितनाशकत्वं यदि अङ्गीक्रियेत तर्हि कः दोषः इति अग्रिमे वाक्ये। न हि सेतुदर्शनमात्रस्य दुरितनाशकत्वं तत्रत्य म्लेच्छानामपि दुरितनाशप्रसङ्गात्। पश्यन्तु, तत्रत्यं म्लेच्छानां दुरितं नश्यति चेत् अस्माकं कापि हानिर्नास्ति, किन्तु सा वस्तुस्थितिस्तु न। यथा गङ्गास्नानेन पापं निवर्तते इत्युक्ते पूर्वोक्तरीत्या तत्रत्याः ये प्रतिदिनं तत्र स्नानं कुर्वन्ति तेषां पापमेव न स्यात् इति न उचितं खलु? तद्वत् प्रकृतेपि न हि सेतुदर्शनमात्रस्य दुरितनाशकत्वं तत्रत्यं म्लेच्छानामपि दुरितनाशप्रसङ्गात्। किन्तु
पश्यन्तु अत्र पङ्क्तौ परिष्कारः अस्ति। भवतां पुस्तके कथमस्ति इति अहं न जानामि। दुष्टां पङ्क्तिम् आदौ वदामि, अनन्तरं समीचीनः पाठः कः इति वदामि। किन्तु परराष्ट्रात् उपस्थानादि इति किञ्चित् लिखितं, तत् परराष्ट्राद् उपस्थानं न विवक्षितमस्ति, परिषद् उपस्थान अथवा परषद् उपस्थान एतावान् अंशः विवक्षितः अस्ति। अयं च पाठः तत्र स्मृत्यनुसारी पाठो वर्तते। मया यथा उक्तं धर्मशास्त्रविदुषां परिषत् सभा आयोजनीया, तत्र गत्वा उद्घोषणं कर्तव्यं, तद् विवक्षितम् अस्ति। तथा च शुद्धः पाठः कीदृशः? किन्तु परिषदुपस्थानादिपूर्वकव्रतकलापविशिष्टस्य इति उचितः पाठः। परराष्ट्रं न विवक्षितमस्ति, परिषदुपस्थानादिपूर्वकव्रतकलापविशिष्टस्य। तथा च छत्रपादुकादिवर्जन अयमेकः अंशः। छत्रं पादुका च वर्जनीया, इतः परं यावत्पर्यन्तं प्रायश्चित्तकर्म न समाप्यते तावत्पर्यन्तम् अनयोर्ग्रहणं नास्ति। छत्रपादुकादिवर्जनं कर्तव्यं। पुनश्च किं कर्तव्यं? दोषोद्घोषणं कर्तव्यं। सभायां तत्र लज्जाम् अनुभूय वक्तव्यं, मया अयं दोषः कृतः अस्ति, अहं तस्य प्रायश्चित्तं कर्तुम् इच्छामि, इदं प्रायश्चित्तम् अस्यां स्मृतौ विहितमस्ति, भवतां सर्वेषाम् अनुज्ञा अस्ति चेत् अहं तत् कर्तुम् इच्छामि, कृपया अनुग्रहं कुर्वन्तु इत्यादिकं तत्र वक्तव्यम्। इदमेव दोषोद्घोषणम् इति पदेन विवक्षितमस्ति। छत्रपादुकादिवर्जन, दोषोद्घोषण, दूरदेशगामित्व, भिक्षाभोजित्वादि नियमानां कृतिसाध्यत्वात् तद्विशिष्टं सेतुदर्शनमपि कृतिसाध्यम् इति विशिष्टरूपेण विधानोपपत्तिः। इति सेतुदर्शने कथं विधेयत्वम् इति एतावता निरूपितम्। ज्ञाने तु ब्रह्मसाक्षात्कारेण प्रपञ्चो निवर्तते इत्यत्र ब्रह्मज्ञाने किञ्चित् विशेषणमस्ति वा? किञ्चित् क्रियाविशिष्टस्य ब्रह्मज्ञानस्य निवर्तकत्वम् इति शास्त्रेण उक्तं वा? तथा नैव उक्तम्। अग्रे वार्तिकवचनानि उदाह्रियन्ते यत्र स्पष्टमस्ति ज्ञानमात्रं निवर्तकम्, अन्यत् किमपि अनापेक्षितम् इति। आत्मज्ञाने तु नास्ति किञ्चित् विशेषणमपि कृतिसाध्यम्। यदि आत्मज्ञानेऽपि किञ्चित् विशेषणं कृतिसाध्यं योजितं स्यादित्युक्ते शास्त्रं यदि तथा ब्रूयात् तर्हि अस्माभिः योजनीयमिति न अभिप्रायः, शास्त्रेण वक्तव्यं किल। आत्मज्ञाने तु नास्ति किञ्चित् विशेषणमपि कृतिसाध्यं येन तद्विशिष्टत्वेनापि विधेयत्वं स्यात्। यदि किञ्चित् कृतिसाध्यं विशेषणम् आत्मज्ञानस्य शास्त्रेण बोधितं स्यात् तर्हि विधेय विशेषण विशिष्टस्य आत्मज्ञानस्यापि विधेयत्वं स्यात्। तथा च सति आत्मज्ञानस्य विहितक्रियात्वेन रूपेण प्रपञ्च निवर्तकत्वम् इति स्वीकर्तुं शक्येत, किन्तु तथा नास्ति इति उच्यते। आत्मज्ञाने तु नास्ति किञ्चिदपि विशेषणं कृतिसाध्यं येन तद्विशिष्टत्वेनापि विधेयत्वं स्यात्। ननु कर्माणि सन्ति किल इति चेत् न, कर्मसमुच्चयस्य निराकरिष्यमाणत्वात्। कर्म यत्किमपि कर्म तत्र विशेषणत्वेन न स्वीकर्तव्यं। भाष्यकारैः विस्तरेण समुच्चय निराकरणं कृतम्। अत्रापि तृतीयपरिच्छेदे सिद्धिकारैः कर्मसमुच्चयस्य निराकरिष्यमाणत्वं वर्तते। पश्चादेका युक्तिः बन्ध पूर्वोक्तरीत्या इयम् अस्माकं गोष्ठ्यां वक्तुं शक्यते। तस्य कृते तु प्रमाणं प्रदर्शनीयं। पूर्वपक्षिणां कृते यदि इयं युक्तिः वक्तव्या तर्हि सप्रमाणं वक्तव्या भविष्यति। बन्धस्य अज्ञानमात्र हेतुकत्वेन ज्ञानातिरिक्त निवर्तक अनपेक्षणाच्च। बन्धः यदि केवलाज्ञान प्रयुक्तः तर्हि ज्ञानातिरिक्तं किमपि बन्धनिवर्तकं नापेक्षितम्। बन्धस्य अज्ञानमात्र प्रयुक्तत्वं यदि वर्तते, बन्धः अज्ञानमात्र प्रयुक्तः यदि स्यात् तर्हि मोक्षः ज्ञानमात्रेण भवेत्। ज्ञानातिरिक्तं तत्र निवर्तकं किमपि नापेक्षितम्। इयम् एका युक्तिः अत्र स्मर्तुं शक्यते। किन्तु तत्र प्रश्नो भवति, बन्धस्य अज्ञानमात्र हेतुकत्वं कुत्र? अज्ञानमात्र हेतुकत्वम् इत्यत्र बहुव्रीहि समासो वर्तते।
मया बहुवारम् उक्तं कप् प्रत्ययः दृश्यते चेत् बहुव्रीहि समासः इति ज्ञातव्यम्। बन्धः अज्ञानमात्रहेतुकः। अज्ञानमात्रं हेतुः यस्य बन्धस्य सः बन्धः अज्ञानमात्रहेतुकः तस्मिन् बन्धे अज्ञानमात्रहेतुकत्वं वर्तते। बन्धस्य अज्ञानमात्रहेतुकत्वं यदि वर्तते तर्हि ज्ञानातिरिक्तं तन्निवृत्त्यर्थं नापेक्षितं। ज्ञानमात्रनिवर्त्यत्वं तत्र आयाति। ततः परम् अयमेव प्रश्नः, बन्धस्य अज्ञानमात्रहेतुकत्वं सिद्धं वा? बन्धः अज्ञानमात्रप्रयुक्तः इत्यत्र किं मानं तद्बोधयितुं मानद्वयम् अत्र प्रदर्शितम् अस्ति। बन्धस्य अज्ञानहेतुकत्वञ्च मायां तु प्रकृतिं विद्यात्। अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः इत्यादि श्रुतिस्मृतिन्यायसिद्धम्। बन्धं प्रति अज्ञानमात्रं हेतुः इति कथं सिद्धं? मायां तु प्रकृतिं विद्यात्। माया एव सर्वस्याप्युपादानकारणं। प्रकृतिशब्दः उपादानवाची इति तत्र तत्र अधिकरणेषु निरूपितं वर्तते। किञ्च माया विषये उक्तम्, अज्ञान विषये न उक्तमिति न। अत्र स्मृतौ साक्षात् अज्ञानपदं वर्तते। अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। तर्हि मोहं प्रति अज्ञानं कारणमिति स्पष्टं निर्देशो वर्तते। इत्यादि श्रुतिस्मृतिन्यायसिद्धम्। श्रुतिः उदाहृता मायां तु प्रकृतिं विद्यात्। स्मृतिः उदाहृता अज्ञानेन आवृतं ज्ञानं तेन मुह्यन्ति जन्तवः। न्यायः कः? न्यायः उदाहृतो वा इत्युक्ते न्यायोऽपि अत्र अग्रिमे वाक्ये वर्तते। वक्ष्यते च अग्रे इत्युक्ते बन्धस्य अज्ञानोपादानकत्वम् अग्रे अज्ञानपेटिका इति विस्तरेण वर्तते, तत्रापि निरूप्यते। इदानीम् एका युक्तिः इत्युक्ते न्यायसिद्धमिति अस्ति खलु। कः न्यायः, कुत्र सः न्यायः सिद्धः इति वक्तव्यं। तदर्थं पश्यन्तु, अज्ञाननिवर्तकज्ञानस्य च उत्पत्तिम् अन्तरेण अन्यापेक्षा नास्ति इति शुक्त्यादिज्ञाने दृष्टम्। तस्मिन् स्थले सः न्यायः, सः नियमः व्युत्पादितो वर्तते। शुक्तिरूप्यं ज्ञानेन निवर्तते। शुक्तिरूप्यनिवर्तकं ज्ञानं किम् इत्युक्ते शुक्तिज्ञानं। शुक्तिज्ञानम् उत्पन्नं चेत् शुक्तिरूप्यं निवर्तते। शुक्तिज्ञानेन रजतस्य निवृत्तिः कर्तव्या चेत् अन्यत् किमपि विशेषणम् अपेक्षितं वा? नैव अपेक्षितं। केवलं शुक्तिज्ञानम् उत्पन्नं चेत् पर्याप्तं। तत्र अन्यत् किञ्चित् विशेषणसहितं शुक्तिज्ञानं रजतस्य निवर्तकम् इति नास्ति। तर्हि एतादृशस्थले अस्माभिः न्यायोऽपि व्युत्पादितो वर्तते। ज्ञानातिरिक्तं किमपि कारणं बन्धनिवृत्त्यर्थं नापेक्षितम् इति। अज्ञाननिवर्तकज्ञानस्य च उत्पत्तिमन्तरेण अन्यापेक्षा नास्ति इति शुक्त्यादिज्ञाने दृष्टम्। इतः परम् आकरग्रन्थेषु अस्माकं प्राचीनैराचार्यैः अयमंशः उक्तो वा, सिद्धिकाराः स्वयमेव किञ्चित् वदन्ति वा इत्युक्ते तथा न। प्राचीनानाम् आचार्याणाम् अस्मिन् अंशे सम्मतिरस्ति। कस्मिन् अंशे? ज्ञानमात्रमपेक्षितं, ज्ञानातिरिक्तं किञ्चित् निवर्तकतावच्छेदककोटौ नैव अपेक्षितं, ज्ञानमात्रं पर्याप्तम् इति अयमंशः वार्तिकम् उदाहृत्यापि उपपादयितुं शक्यते। अत्र वार्तिकद्वयम् उपन्यस्तम् अस्ति। प्रथमं वार्तिकं तु अत्यन्तं प्रसिद्धं, यतो हि तृतीयमिथ्यात्वे विस्तरेण व्याख्यातम् अस्ति। किन्तु अधुना तु तत्रत्यस्य एकस्य अंशस्य प्रकृते विवक्षा अस्ति इति कृत्वा पुनरपि सिद्धिकारैः उदाह्रियते। पश्यन्तु, भवन्तः सर्वेपि इमं वार्तिकं जानन्ति इति चिन्तयामि अहं। तथा च उक्तं वार्तिककृद्भिः तत्त्वमस्यादिवाक्योत्थ सम्यक् धीजन्ममात्रतः अविद्या सह कार्येण नासीदस्ति भविष्यति इति। पश्यन्तु, अत्र अधुना अपेक्षितः अंशः कः? जन्ममात्रतः इति, तावदेव पर्याप्तम्, अन्यत् किमपि नापेक्षितमिति। अविद्या नासीदस्ति भविष्यति इति कदा स्यात्?
अविद्यायाः त्रैकालिकः निषेधः कदा स्यात् इत्युक्ते तादृशज्ञानं केवलम् उत्पन्नं चेदेव पर्याप्तम्, अन्यत् किमपि अतिरिक्तं ज्ञानातिरिक्तं किमपि नापेक्षितम् इति प्रकृते अस्माकं विवक्षितः अंशः अस्ति। तथा च उक्तं वार्तिककृद्भिः तत्त्वमस्यादि वाक्योत्थसम्यग्धीजन्ममात्रतः अविद्या सह कार्येण नासीदस्ति भविष्यति इति। अग्रिमं वार्तिकं तु नूतनं वर्तते, प्रथमतः एव वार्तिककारैः उदाहृतं। प्रत्यग्याथात्म्यधीरेव प्रत्यगज्ञानहानिकृत् सा च आत्मोत्पत्तितः न अन्यत् ध्वान्तध्वस्तौ अपेक्षते इति वर्तते। अहं पदच्छेदादिकं कृत्वा किमर्थम् उक्तवान् इत्युक्ते मदीयपुस्तके तत्र स्पेस् इत्यादिकं सम्यक् न दत्तमस्ति, अतः भवतां पुस्तकं पश्यन्तु, सम्यक् यत्र स्पेस् अपेक्षितं तत्र स्पेस् कुर्वन्तु इति सर्वं पश्यन्तु। प्रत्यग्याथात्म्यधीः एव प्रत्यगज्ञानहानिकृत् सा, अनन्तरं स्पेस् अपेक्षितं, सा च आत्मोत्पत्तितः न अन्यत् ध्वान्तध्वस्तौ अपेक्षते इति वार्तिकं वर्तते। यत्र शोधनं कर्तव्यं यदि भवतां पुस्तके तर्हि कृपया शोधनं कुर्वन्तु। प्रत्यग्याथात्म्यधीः आत्मविषयकं परमात्मकं ज्ञानम् इत्यर्थः। तत्त्वमस्यादि महावाक्यजन्या अखण्डाकारा अंतःकरणवृत्तिः प्रत्यग्याथात्म्यधीः इति पदेन विवक्षिता अस्ति। साधीः तत् ज्ञानं सः ब्रह्म साक्षात्कारः किं करोति? साधीः कीदृशी? प्रत्यगज्ञानहानिकृत् आत्मविषयकस्य अज्ञानस्य नाशकं, नाशिका हानिकृत् प्रत्यगज्ञानहानिकृत्। ब्रह्म साक्षात्कारः ब्रह्म विषयक अज्ञान निवृत्तिकारणम् इत्याशयः। किंच अस्तु सा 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 प्रत्यग्याथात्म्यधीः अथवा ब्रह्म साक्षात्कारः ध्वान्तध्वस्तौ अज्ञान निवृत्तिं प्रति, ध्वान्तं तमः अज्ञानम् इति प्रकृते अर्थः, ध्वान्तध्वंसः अज्ञान निवृत्तिः। तत्र अज्ञान निवृत्त्यर्थम् आत्मज्ञानेन किं किम् अपेक्षितम्? अन्यत् किमपि नापेक्षितं। स्वात्मोत्पत्तितः अन्यत् किमपि नापेक्षितं। ज्ञानम् उत्पत्तिमात्रेण अज्ञानस्य निवृत्तिं करोति। अत्र स्वात्मोत्पत्तौ इत्यत्र आत्मपदं स्वपरं स्वस्य अपेक्षया अन्यत् किमपि नापेक्षितमिति। अन्यथा आत्मनः उत्पत्तिः इत्यादि न चिन्तयन्तु। तत्र स्वात्मोत्पत्तौ ज्ञानं, स्वात्मोत्पत्तौ इत्युक्ते स्वस्य उत्पत्तौ, ज्ञानं स्वस्य उत्पत्तिं विना अन्यत् किमपि कारणं नापेक्षते इति आशयः अस्ति। प्रत्यग्याथात्म्यधीरेव प्रत्यगज्ञानहानिकृत् सा च आत्मोत्पत्तितः अन्यत् द्वारं नान्यत् किमपि ध्वान्तध्वस्तौ अपेक्षते इति च। तथा च आभ्यां वार्तिकाभ्याम् इदं सूचितं यत् प्राचीनानाम् आचार्याणामपि मते ज्ञानातिरिक्तं किञ्चित् बन्धनिवर्तकं नास्ति, ज्ञानमेव निवर्तकम्। तत्र विहितक्रियात्वेन रूपेण निवर्तकत्वं नास्ति। अत एव च अवस्थाभेदोऽपि तत्र उपनिषत्सु वा भगवद्गीतायां वा निरूपितः। व्यवहारदशा अन्या, परमार्थदशा अन्या इति स्पष्टं विभागं कृत्वा अस्माकं वेदान्तशास्त्रे निरूपणम् अस्ति। अत एव यत्र हि द्वैतमिव भवति तदितरः इतरं पश्यति, यत्र त्वस्य सर्वमात्मैवाभूत् तत् केन कं पश्येदित्यादि श्रुतिः। या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जाग्रति भूतानि सा निशा पश्यतो मुनेः। एतत् प्रमाणद्वयं श्रुतिस्मृतिद्वयं किमर्थम् उदाहृतम् इत्युक्ते अवस्थाभेदः प्रदर्शनीयः इति कृत्वा ज्ञानावस्था, ज्ञानात् प्राक् कीदृशी अवस्था, ज्ञानानन्तरं कीदृशी अवस्था,
इति सम्यक् ज्ञातव्यं वर्तते। यत्र हि द्वैतम् इव भवति इति श्रुत्यर्थस्तु स्पष्टः एव। तत्र विशेषेण वर्णनीयं किमपि नास्ति। अस्माभिः परिभाषादिग्रन्थेषु आदावेव सा श्रुतिः दृष्टा अस्ति। किमर्थम् उदाहृता इति स्मरन्तु, सङ्गतिं स्मरन्तु, अवस्थाभेदः प्रदर्शनीयः इत्येतदर्थम्। गीतायामपि या निशा सर्वभूतानाम् इत्यत्र वाक्यार्थो वर्तते। संक्षेपेण वक्तव्यं चेत् सर्वभूतानां निशा परमार्थतत्त्वलक्षणा निशा, तस्यां निशायां संयमी जागर्ति। आचार्य, अत्र अवस्थाभेदस्य का संगति? अवस्थाभेदस्य विवक्षा तु अत्र नास्ति। तदेव ज्ञानावस्थायां कोऽपि व्यवहारो नास्ति तत्र किं कारणं? ज्ञानमेव कारणं। ज्ञानम् उत्पन्नम् इति कृत्वा इतः परं व्यवहारो नास्ति, व्यवहारं प्रति प्रयोजकीभूतम् अज्ञानं नास्ति इति कृत्वा व्यवहारोऽपि नास्ति। ज्ञानमात्रेण इतः परं कोऽपि व्यवहारो न भविष्यति। केनकं पश्येत् इति। ज्ञानम् उत्पन्नं चेत् केनकं पश्येत्, ततः परं व्यवहारो नास्ति इति बोधनीयं। तत्प्राक् यत्र हि द्वैतमिव भवति तदितरः इतरं पश्यति, इतरः इतरं शृणोति इत्यादि दीर्घं वाक्यं वर्तते। यस्य तु सर्वम् आत्मैवाभूत्, आत्मैवाभूत् इत्युक्ते ज्ञानम् उत्पन्नम् इत्याशयः। ब्रह्मसाक्षात्कारः उत्पन्नः, ततः परं केनकं पश्येत् इत्युक्ते अन्यत् किमपि कारणं निवृत्त्यर्थं नापेक्षितम्, इतः परं नास्ति। ज्ञानोत्पत्तिमात्रेण ततः परं व्यवहारो नास्ति इति बोधयितुम्। या निशा सर्वभूतानां तस्यां जागर्ति संयमी। सर्वभूतानां निशा इत्युक्ते परमार्थतत्त्वलक्षणा निशा। तत्र जागर्ति संयमी, यस्य इन्द्रियजयो वर्तते सः एव ब्रह्म ज्ञात्वा तस्यां सर्वभूतानां कृते या निद्रा परमार्थतत्त्वलक्षणा निद्रा, तस्यां सः संयमी जागर्ति। यस्यां जागृति भूतानि इत्युक्ते व्यवहारदशा, तत्र सा अस्य मुनेः कृते निशा भवति इति। यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। तत्र भाष्ये महान् वाक्यार्थो वर्तते। तत्र अस्माभिः एतावानेव अंशः ज्ञातव्यः अस्ति। परमार्थतत्त्वलक्षणायां निशायाम् अज्ञाननिद्रातः प्रबुद्धः संयमी जागर्ति। या तु अविद्यालक्षणनिशा, तस्यां तु निशायां भूतानि जाग्रति इति अत्र अवस्थाभेदः प्रदर्शनीयः। तस्मात् एतावत्पर्यन्तम् अन्यः कोऽपि प्रकारो न सम्भवति इति कृत्वा ज्ञानत्वेन अधिष्ठानप्रमात्वेनैव ज्ञानस्य निवर्तकत्वम् इति आगतं। निगमनं कृत्वा पुनश्च एकं स्थलम् अवशिष्यते इति पूर्वपक्षः अनुवर्तते। तस्मात् अधिष्ठानप्रमात्वेन आत्मज्ञाननिवर्त्यत्वात् शुक्तिरूप्यादिषु इव बन्धेऽपि मिथ्यात्वं सिद्धम् इति उदाहृतानां स्थलानां विमर्शं कृत्वा पारिशेष्यात् इदमेकमेव अवशिष्यते इति उक्तं। किन्तु इतोपि एकं स्थलमस्ति यत्र सत्यस्यापि ज्ञाननिवर्त्यत्वम् अस्ति। तत् स्थलं पूर्वं न उपन्यस्तमिति कृत्वा पूर्वपक्षिणा अधुना विस्तरेण तस्य उपन्यासः क्रियते। पश्यन्तु, नैयायिकमतम् आलोच्य अत्र विचारः। ईश्वरज्ञानं कार्यसामान्यस्य कारणम् इति। साधारणकारणानि 8 इति तार्किकैः स्वीक्रियन्ते। ईश्वरः, ईश्वरेच्छा, ईश्वरज्ञानं, कृतिः इति तदस्ति। अनन्तरम् अधिक कालः, अदृष्टं, प्रागभावः, प्रतिबन्धकाभावः इति इमानि साधारणकारणानि तार्किकैः स्वीकृतानि सन्ति। 8 साधारणकारणानि इति वदन्ति। तत्र ईश्वरज्ञानस्यापि कारणत्वं वर्तते। इदानीं पश्यन्तु, तर्हि घटध्वंसो जातः। घटध्वंसं प्रति ईश्वरज्ञानं कारणं न वा इत्युक्ते तार्किकैर्वक्तव्यं, कार्यत्वावच्छिन्नं प्रति यदि ईश्वरज्ञानं कारणं, घटध्वंसोऽपि एकं कार्यं, तर्हि घटध्वंसं प्रति ईश्वरज्ञानं कारणमेव। तर्हि ईश्वरज्ञाननिवर्त्यत्वं घटे वर्तते। तार्किकाणां मते घटः सत्यः। तर्हि सत्योऽपि घटः ईश्वरज्ञानेन निवर्तते। सत्योऽपि घटः ईश्वरज्ञानेन निवर्तते। तर्हि सत्यस्यापि ज्ञाननिवर्त्यत्वम् अङ्गीकृतं तार्किकैः। तद्वत् शास्त्रं प्रमाणं कृत्वा सत्योऽपि प्रपञ्चः ब्रह्मज्ञानेन निवर्तताम्
ज्ञाननिवर्त्यत्वान्यथानुपपत्या प्रपञ्चे मिथ्यात्वं कल्पनीयम् इति कस्तव आग्रहः? तार्किकैः स्वीकृतं खलु ईश्वरज्ञानेन सत्योऽपि घटः निवर्तते, तद्वद् भवतु। तर्हि तत्र एवं प्रश्नः कर्तव्यः, ईश्वरज्ञानेन सत्योऽपि घटः निवर्तते इति भवता उक्तं, तत् केन अभिप्रायेण इत्युक्ते ईश्वरज्ञानं साधारणं कारणं, यत्किमपि कार्यं भवतु तत्र ईश्वरज्ञानं कारणमिति स्वीकर्तव्यमिति कृत्वा। किन्तु वयं पृच्छामः, ईश्वरस्य कर्तृत्वं वर्तते, सकलकार्यं प्रति कर्तृत्वम् ईश्वरस्य वर्तते, केन रूपेण, कारणत्वं केन रूपेण वर्तते? ईश्वरः कर्ता इति केन अभिप्रायेण? तत्र कर्तृत्वं कीदृशम्? उपादान गोचर अपरोक्षज्ञान चिकीर्षा कृतिमत्वं कर्तृत्वम् इति तार्किकाणामेव परिभाषा। तर्हि ईश्वरज्ञानस्य घटध्वंसं प्रति कारणत्वं वक्तव्यं चेत् केन रूपेण तार्किकैर्वक्तव्यम्? उपादान विषयक अपरोक्षज्ञानत्वेन रूपेण। ईश्वरज्ञानं घटध्वंसस्य कारणं केन रूपेण इत्युक्ते इदानीम् ईश्वरज्ञानं क्षित्यङ्कुरादीनां कारणं केन रूपेण? उपादानगोचरज्ञानत्वात् इति तार्किकैरुच्यते। तद्वत् प्रकृतेपि ईश्वरज्ञानं घटध्वंसस्य कारणं चेत् कारणत्वम् ईश्वरज्ञानस्य केन रूपेण? ईश्वरज्ञानं केन रूपेण तद् घटध्वंसस्य कारणम्? उपादानगोचर अपरोक्षज्ञानत्वेन रूपेण ईश्वरज्ञानस्य कारणत्वं वाच्यम्। ईश्वरज्ञानस्य तार्किकमते कारणत्वं केन रूपेण इत्युक्ते मया इदं वेदान्तिना इदं कल्प्यते इति न, तार्किकाणामेव परिभाषा अस्ति। उपादानगोचर अपरोक्षज्ञानत्वेन रूपेण ईश्वरज्ञानस्य कारणत्वम् इति तैरुच्यते। इदानीं पश्यन्तु, यदि इयं तार्किकाणां परिभाषा, यद्ययं तार्किकाणां सिद्धान्तः, तर्हि ध्वंसं प्रति ईश्वरज्ञानस्य कारणत्वमेव नास्ति। कथम्? उपादान विषयक अपरोक्षज्ञानत्वेन रूपेण ईश्वरज्ञानस्य कारणत्वं वक्तव्यं, घटध्वंसस्य उपादानमेव नास्ति तार्किकाणां मते। घटध्वंसस्य उपादानं किञ्चित् स्यात्, उपादान विषयकम् अपरोक्षज्ञानम् ईश्वरस्य वर्तते इति कृत्वा ईश्वरः उपादान विषयक अपरोक्षज्ञानवान् वर्तते, तज्ज्ञानम् उपादान विषयक अपरोक्षज्ञानत्वेन रूपेण कारणम् इति वक्तव्यम्। किन्तु घटध्वंसस्य उपादानमेव नास्ति। पश्यन्तु, उपादानमिति यदि अस्माकं पदं, तर्हि तदीयं पदं किं? समवायिकारणम् इति। घटध्वंसस्य समवायिकारणं किम्? घटध्वंसस्य समवायिकारणं नैव वर्तते तार्किकाणां मते। कुतः इत्युक्ते समवायिकारणं तदेव यत्र कार्यं समवायसम्बन्धेन वर्तते, समवायसम्बन्धेन उत्पद्यते। इदानीं घटध्वंसः क्व समवायसम्बन्धेन वर्तते? ध्वंसः कदापि समवायसम्बन्धेन कुत्रापि न भवितुम् अर्हति। ध्वंसः स्वप्रतियोगि समवायिकारणे स्वरूपसम्बन्धेन वर्तते इति तार्किकाणाम् आशयः। अभावः सर्वदापि स्वाधिकरणे स्वरूपसम्बन्धेन वर्तते। तर्हि घटध्वंसः अपि स्वाधिकरणे कपालादौ स्वरूपसम्बन्धेन वर्तते इत्येव तार्किकाः वदन्ति। घटध्वंसः कुत्रापि समवायसम्बन्धेन न वर्तते। तर्हि समवायसम्बन्धेन न वर्तते चेत् तस्य समवायिकारणं किमपि नास्ति। तर्हि तार्किकाणां मते घटध्वंसस्य उपादानं नास्त्येव, घटध्वंसस्य समवायिकारणं नास्त्येव। यदि तस्यापि उपादानं किमपि स्यात् तर्हि घटध्वंसस्य अभावत्वमेव न स्यात्, भावत्वमेव स्यात्। यस्य उपादानं किञ्चित् वर्तते, सः यस्य कार्यस्य उपादानकारणं वर्तते, तत् कार्यं भावरूपमेव भवति। अभावस्य उपादानं नास्ति इति तैरपि अङ्गीक्रियते। तदनुसारेण चिन्तनं क्रियते चेत् ईश्वरज्ञानेन सत्योऽपि घटः निवर्तते इति पुनः अनुदाहरणम्। यतोहि ईश्वरज्ञानस्य निवर्तकता उपादानगोचर अपरोक्षज्ञानत्वेन रूपेण वक्तव्या। किन्तु इदानीं घटध्वंसस्य उपादानमेव नास्ति, तस्यापि उपादानकारणं स्वीक्रियते चेत् ध्वंसस्य अभावत्वं न स्यात्, भावत्वापत्तिः स्यात् इति इमे क्लेशाः सन्ति। अतः घटध्वंसस्य ईश्वरज्ञानं कारणं न इति स्वीकर्तव्यम्। अस्तु, घटध्वंसस्य ईश्वरज्ञानं कारणं न चेत् ईश्वरः सर्वज्ञः इति कथम्?
ईश्वरस्य सर्वज्ञत्वं वक्तव्यं खलु, सकलकारणत्वम् अस्ति इति कृत्वा सर्वज्ञत्वम् इति वक्तव्यं। किन्तु इदानीं ध्वंसं प्रति ईश्वरः कारणं न, ईश्वरज्ञानं कारणं न इति आगतं। तर्हि कथम् ईश्वरस्य सर्वज्ञत्वम् इति प्रश्नो भवति। किन्तु अत्यन्तं साधारणः प्रश्नः अयम्। अत्यन्ताभावं प्रति ईश्वरः कारणं न, अत्यन्ताभावस्य नित्यत्वात्। किन्तु अत्यन्ताभावं सः जानाति, कारणं न चेत् सर्वज्ञत्वं नास्ति इति किमर्थम्? अत्यन्ताभावः नैयायिकानां मते नित्यः। अत्यन्ताभावस्य नित्यत्वादेव ईश्वरोऽपि अत्यन्ताभावं प्रति कारणं न, ईश्वरज्ञानम् अपि अत्यन्ताभावं प्रति कारणं न। तर्हि ईश्वरः अत्यन्ताभावस्य कारणं न, ईश्वरज्ञानम् अत्यन्ताभावस्य कारणं न, तावता ईश्वरः सर्वज्ञो न इति न। अत्यन्ताभावस्य अत्यन्ताभावनिरूपितकारणत्वं मास्तु, किन्तु ईश्वरज्ञाने अत्यन्ताभावः विषयो भवतु, कः क्लेशः? तद्वत् प्रकृतेऽपि ध्वंसं प्रति ईश्वरस्य वा ईश्वरज्ञानस्य वा कारणत्वं मास्तु, किन्तु ईश्वरज्ञानस्य अत्यन्ताभावविषयकत्वं यथा वर्तते तद्वत् ध्वंसविषयकत्वं भवतु इति आशयेन अग्रिमः सरलः ग्रन्थः वर्तते। पश्यन्तु। यत्तु इति पुनः अपि पूर्वपक्षः, अनन्तरं तत्समाधानं। यत्तु ईश्वरज्ञानेन सत्यं घटादि निवर्तते इति तत् इति प्रत्युदाहरणं तन्न कुतः? ईश्वरज्ञानस्य तार्किकमते अपि उपादानगोचर अपरोक्षज्ञानत्वेन एव कारणत्वात् अभावस्य च निरुपादानत्वात् अभावं प्रति कारणत्वे मानाभावात् सोपादानत्वे तु समवेतत्वेन तस्यापि भावत्वापत्तेः अत्यन्ताभावादिवच्च तदजन्यत्वेपि ध्वंसस्य तद्विषयत्व उपपत्तेः इति। पश्यन्तु, पंचम्यन्तं पदं बहुत्र प्रयुक्तम् इत्युक्ते संगतिः स्मर्तव्या। एकैकां शङ्कां कृत्वा अग्रिमं वाक्यं योजनीयं वर्तते। ईश्वरज्ञानस्य कारण तार्किकमतेऽपि कारणत्वं यदि वाच्यं तर्हि केन रूपेण वाच्यम्? उपादानगोचर अपरोक्षज्ञानत्वेन रूपेण कारणत्वं वाच्यं। तर्हि घटध्वंसं प्रति ईश्वरज्ञानस्य कारणत्वम् अपि अनेन रूपेण एव वाच्यं, किन्तु वक्तुं न शक्यते अभावस्य उपादानं नास्ति इति कृत्वा। अभावस्य उपादानं नास्ति, अतः अभावं प्रति ईश्वरज्ञानस्य कारणत्वं वक्तव्यं चेत् मानमपि नास्ति। अस्तु, उपादानं किञ्चित् स्वीक्रियते चेत् अभावस्य भावत्वं स्यात्, तदानीं शङ्का कर्तव्या। तर्हि अभावं प्रति ईश्वरज्ञानस्य कारणत्वमेव नास्ति चेत् ईश्वरज्ञानस्य सर्वविषयकत्वं कथम्? ईश्वरस्य सर्वज्ञत्वं कथं? तत्र उत्तरं, भोः, अत्यन्ताभावं प्रति ईश्वरज्ञानं कारणं न, किन्तु अत्यन्ताभावः ईश्वरज्ञानस्य विषयः। यथा अत्यन्ताभावविषयकत्वं वर्तते तद्वद्ध्वंसविषयकत्वमपि भवतु, कः क्लेशः इति उच्यते। अत्यन्ताभावादिवच्च तदजन्यत्वेपि, ईश्वरज्ञान अजन्यत्वेपि ध्वंसस्य तद्विषयत्वोपपत्तेः। अत्यन्ताभावः ईश्वरज्ञानजन्यः न, किन्तु ईश्वरज्ञानस्य विषयः। तद्वत् ध्वंसः ईश्वरज्ञानजन्यो न, किन्तु ईश्वरज्ञानस्य विषयः इति अवश्यं स्वीकर्तुं शक्यते। किञ्च एतावत्पर्यन्तं यत् निरूपणं तत् तार्किकपरिभाषाम् अङ्गीकृत्यैव निरूपितम्। इत्युक्ते तार्किकैः यादृशी प्रक्रिया उच्यते तां प्रक्रियां स्वीकृत्यैव निरूपणं कृतं। वस्तुतस्तु तार्किकैः यादृशम् ईश्वरज्ञानम् अङ्गीकृतं तत् केनापि दार्शनिकेन नाङ्गीकर्तुं शक्यते। नित्यम् एकं सर्वविषयकम् ईश्वरज्ञानम् इति तार्किकैरुच्यते खलु। अस्मिन् अंशे अन्येषां दार्शनिकानां सम्प्रतिपत्तिर्नास्ति। एकं नित्यम् ईश्वरज्ञानं सर्वविषयकम् इति तार्किकैरुच्यते, अस्माकं तत्र सम्प्रतिपत्तिर्नास्ति। कुतः? अस्माकं मते ईश्वरस्य मायावृत्तिरूपं जन्यज्ञानं वर्तते। यदि तु स्वरूपज्ञानं स्वीक्रियते तर्हि तस्य निर्विषयकत्वमेव। पश्यन्तु, ईश्वरज्ञानं द्वेधा अङ्गीकर्तुं शक्यते अस्माभिः।
मायावृत्तिरूपं जन्यज्ञानं स्वीकर्तुं शक्यते अथवा स्वरूपज्ञानं स्वीकर्तुं शक्यते। स्वरूपज्ञानं स्वीक्रियते चेत् तस्य निर्विषयकत्वमेव, सर्वविषयकत्वं नास्ति। वृत्तिज्ञानं स्वीक्रियते चेत् तत्र सर्वविषयकत्वम् आगच्छति किन्तु नित्यत्वं नागच्छति। अतः नित्यम् एकं सर्वविषयकम् ईश्वरज्ञानम् इति तार्किकैः स्वकीय गोष्ठ्याम् एव वक्तुं योग्यः अंशः। केवलं वेदान्तिना इति न, अन्येन केनापि दार्शनिकेन तादृशं ज्ञानं नाङ्गीकृतमस्ति इति अग्रिमया पङ्क्त्या उच्यते। न च तादृगीश्वरज्ञाने सम्प्रतिपत्तिरपि अन्येषाम् इति न काप्यनुपपत्तिः। तादृगीश्वरज्ञाने, तादृगीश्वरज्ञानम् इत्युक्ते नित्यम् एकं सर्वविषयकम् इति यत् तार्किकैरुच्यते, तादृगीश्वरज्ञाने अन्येषां सम्प्रतिपत्तिः न च वर्तते, अतः काप्यनुपपत्तिरपि नास्ति। इतः परं निगमनं निगमनांशः अत्यन्तं सरलः वर्तते। अग्रिमया पङ्क्त्या सिद्धिकाराः किं बोधयितुम् इच्छन्ति इत्युक्ते शुक्तिरूप्यस्थले यथा प्रक्रिया तथैव प्रक्रिया प्रपञ्चस्थलेपि किञ्चिदपि वैलक्षण्यं नास्ति। किञ्चिदपि वैलक्षण्यं नास्ति इत्युक्ते न्यायामृतकारैः एकं वैलक्षण्यं प्रदर्श्यते अग्रे, किन्तु प्रक्रियास्तरे यया प्रक्रियया शुक्तिरूप्यस्य मिथ्यात्वम् उच्यते तयैव प्रक्रिया प्रपञ्चस्य मिथ्यात्वम् अपि उच्यते। प्रक्रियायां वैलक्षण्यं नास्ति। अन्यत् किञ्चित् वैलक्षण्यं स्यात् तन्यायामृतकारैः उद्भाव्यते, तस्य समाधानमपि क्रियते, किन्तु अग्रिमा पङ्क्तिः किमर्थम् आरभ्यते इति सम्यक् स्मरन्तु। यथा यथैव शुक्तिरूप्यस्थले प्रक्रिया तथैव प्रपञ्चस्थलेऽपि प्रक्रिया इति बोधयितुं निगमनवाक्यवत् इदं वर्तते। यथा च शुक्त्यादिज्ञानस्य रूप्यादिनिवर्तकत्वम् अप्रामाण्यज्ञानविरहम् अपेक्षते। पश्यन्तु, शुक्तिज्ञानेन रूप्यं निवर्तते, किन्तु शुक्तिज्ञानं परमात्मकमपेक्षितं। शुक्तिज्ञानस्य अप्रामाण्य आस्कन्दितत्वम् अस्ति चेत् तेन प्रयोजनं नास्ति। शुक्तिज्ञानं यतः अधिष्ठानप्रमा अत एव रूप्यस्य निवर्तिका इति यथा तत्र तद्वदेव प्रकृतेऽपि। पश्यन्तु पङ्क्तिः कथमस्ति। शुक्त्यादिज्ञानस्य रूप्यादिनिवर्तकत्वम् अप्रामाण्यज्ञानविरहम् अपेक्ष्य, अप्रामाण्य ज्ञान अनास्कन्दितमिदं ज्ञानं भवेत् इत्युक्ते प्रामाण्यनिश्चयः अपेक्षितः। प्रामात्मकमेव ज्ञानं रूप्यस्य निवर्तकं भवति। अप्रामाण्यशङ्का कलङ्कितं शुक्तिज्ञानं रूप्यस्य निवर्तकं न इति आशयः। यथा च शुक्त्यादिज्ञानस्य रूप्यादिनिवर्तकत्वम् अप्रामाण्यज्ञानविरहम् अपेक्ष्यैव एवम् आत्मज्ञानस्यापि। पश्यन्तु, अत्र पङ्क्तौ शोधनम् अस्ति। अहं मन्दं मन्दं पठामि, पङ्क्तिः सम्यक् क्रियतां। बहुत्र नाम स्थलद्वयं वा स्थलत्रयं वा अस्ति यत्र शोधनं कर्तव्यमस्ति। भवतां पुस्तकं सम्यक् तत्र पश्यन्तु। श्रवणादि निर्वृत्त असंभावनादि निवृत्तिरूप अप्रामाण्य ज्ञान विरहापेक्षत्वम् इति पदमस्ति। पुनः पठामि मन्दं मन्दं। श्रवणादि निर्वृत्त असंभावनादि निवृत्तिरूप अप्रामाण्य ज्ञान विरह अपेक्षत्वम्। आत्मज्ञानस्य एतादृश अप्रामाण्य ज्ञान विरह अपेक्षत्वम्। यथा शुक्ति ज्ञानस्य अप्रामाण्य विरहः अप्रामाण्य ज्ञान विरहम् अपेक्षैव रूप्य निवर्तकत्वं, तद्वत् आत्मज्ञानस्य प्रपंच निवर्तकत्वमपि एतादृश अप्रामाण्य ज्ञान विरहम् अपेक्षैव भवति इति वक्तुं। किन्तु तत्र पश्यन्तु, श्रवणेन प्रमाणासंभावना रूपः प्रतिबन्धकः निवर्तते, मननेन प्रमेय असंभावना रूपः प्रतिबन्धकः निवर्तते, निदिध्यासनेन विपरीत भावना रूपः प्रतिबन्धकः निवर्तते इति प्रक्रिया तु विस्तरेण आकरेषु अपि अस्ति। तृतीये चतुर्थे परिच्छेदे च विस्तरेण भविष्यति। प्रकृते अस्माकं किं वक्तव्यं? श्रवणादिना किं कृतमस्ति? अप्रामाण्यं यथा न स्यात् अप्रामाण्य संभावनायाः निवृत्तिः कृता अस्ति। श्रवणादि निर्वृत्त असंभावनादि निवृत्ति, श्रवणादिना निर्वृत्ता संपादिता उत्पादिता। का उत्पादिता?
असंभावना रूप प्रतिबंधकस्य निवृत्तिः संपादिता वर्तते। श्रवणादि निवृत्त असंभावनादि रूप अप्रामाण्य ज्ञान विरह अपेक्षत्वम् इति न किंचिदधिकं कल्पितम्। शुक्तिरूप्यस्थले यथा तद्वदेव अत्रापि अप्रामाण्य ज्ञान विरहम् अपेक्षैव शुक्ति ज्ञानस्य रूप्यनिवर्तकत्वम्, अत्रापि अप्रामाण्य ज्ञान विरहम् अपेक्षैव ब्रह्म साक्षात्कारस्य प्रपंच निवर्तकत्वम्। तद अप्रामाण्य ज्ञान विरहम् अपेक्ष इति अस्य अंशस्य प्रतिपादनार्थं हेतुगर्भ विशेषणत्वेन तदुच्यते। श्रवणादि निर्वृत्त असंभावनादि निवृत्ति रूप अप्रामाण्य ज्ञान विरह अपेक्षत्वम् इति न किंचिदपि अधिकं कल्पितम्। किंचिदपि अधिकं न कल्पितम्, अत्यन्तं सालक्षण्यं वर्तते, किमपि वैलक्षण्यं न वर्तते इति वेदान्तिभिः उच्यते। तत्र न्यायामृतकारैः किंचित् वैलक्षण्यं प्रदर्श्यते। किं वैलक्षण्यम् इत्युक्ते ब्रह्म साक्षात्कारस्य सर्वसुकृत साध्यत्वं वर्तते, शुक्ति ज्ञानस्य तु तथा न। ब्रह्म साक्षात्कारस्य सर्वसुकृत साध्यत्वं वर्तते, शुक्ति ज्ञानस्य उत्पत्त्यर्थं सर्वाणि सुकृतानि अपेक्षितानि वा? तथा नास्ति। यत्किंचित् सुकृत साध्यत्वं स्यात् सर्वं पुण्यम् अपेक्षितं वा तदर्थं? ब्रह्म साक्षात्कारस्य सर्वसुकृत साध्यत्वं वर्तते, शुक्ति ज्ञानस्य तथा न इति वैलक्षण्यमस्ति खलु इति न्यायामृतकारैः तत्र आक्षेपः कृतः। समाधानं किम्? एतादृशः प्रश्नः किं कुत्र अन्तर्भवति इत्युक्ते असदुत्तरं जातिः वैधर्म्य समाजातिः इयं जल्पकथायां नैव उद्भावनीयो वर्तते। अहमेकम् उदाहरणम् उक्त्वा तत्र समन्वयं करोमि। केनचित् अनुमानं क्रियते समुद्रः विनाशी जन्यत्वात् घटवत् इति अनुमानप्रयोगः क्रियते। समुद्रः विनाशी जन्यत्वात् घटवत्। तत्र प्रतिवादिना यदि अयम् आक्षेपः क्रियते तर्हि किम् उत्तरमिति उच्यताम्। समुद्रस्तु जलीयः, घटस्तु पार्थिवः। अस्माभिः अनुमानं कृतं समुद्रः विनाशी जन्यत्वात् घटवत्। तत्र प्रतिवादिना दृष्टान्तपक्षयोः वैलक्षण्यम् उच्यते। घटस्तु पार्थिवः, समुद्रस्तु जलीयः। अस्तु, सम्यक्, इदं वैलक्षण्यमस्ति, किन्तु अनेन वैलक्षण्येन प्रकृते किमागतम्? अकिञ्चित्करं वैलक्षण्यं। यत्किमपि वैलक्षण्यं वक्तव्यमिति कृत्वा इदं वैलक्षण्यम् उक्तं। प्रकृते तद्भवतां मतस्य साधकं न भवति। ब्रह्मसाक्षात्कारः सर्वसुकृतसाध्यः, शुक्तिज्ञानं तु न तथा। अस्तु, तेन किम्? यत्किमपि वैलक्षण्यम् उच्यते, एतादृशः प्रश्नः वैधर्म्यसमाजातिः इति तत्र उच्यते। इत्युक्ते तत्र लक्षणम् एवम् उक्तं, परप्रतिषेधार्थं प्रयुक्तं प्रतिषेध असमर्थम् उत्तरवाक्यं जातिः इति। प्रतिषेधार्थं वक्तुम् उद्यमः कृतः, किन्तु प्रतिषेधस्तु न जातः। प्रतिषेधार्थं प्रयुक्तं प्रतिषेध असमर्थम् उत्तरवाक्यं जातिः। प्रकृते तु वैधर्म्यसमाजातिः इति। यत्किमपि वैधर्म्यमुक्तं वैलक्षण्यमुक्तं तस्य प्रकृत उपयोगः कोऽपि नास्ति इति। पश्यन्तु, आत्मज्ञानस्य सर्वसुकृतसाध्यत्वं शुक्त्यादिज्ञानापेक्षया वैलक्षण्यम् इति तु दृष्टान्तदार्ष्टान्तिकयोः वैधर्म्यमात्र उद्भावनात् वैधर्म्यसमाजातिः इत्युक्ते एतादृशः प्रश्नः न कर्तव्यः। कृतः चेत् अस्य किमपि उत्तरमपि न वक्तव्यम् अस्ति। अस्तु, इतः परं निगमनमेव एका शङ्का अवशिष्टा। अज्ञानस्य च समानाधिकरण समानाकार अज्ञान निवर्त्यत्वम् इदं तु अस्माभिः बहुधा पठितं। पटज्ञानेन पटाज्ञानं निवर्तते, न तु घटाज्ञानं। समानविषयकत्वम् अपेक्षितं, समानाधिकरण्यं च अपेक्षितं। देवदत्तस्य ज्ञानेन यज्ञदत्तस्य ज्ञानं न निवर्तते। ज्ञानस्य समानाधिकरण समानाकार अज्ञान निवर्त्यत्वम्, सॉरी, अज्ञानस्य समानाकार समान विषयक ज्ञान निवर्त्यत्वम्। जीवन मुक्ति स्थले एकः क्लेशः अस्ति। ज्ञानं तु उत्पन्नं, प्रपञ्चस्तु न निवर्तते इति एका शङ्का कर्तुं शक्यते। जीवन मुक्तस्य तत्त्वमस्यादि महावाक्यजन्य अखण्डाकार वृत्तिः उत्पन्ना, ब्रह्म साक्षात्कारो जातः, किन्तु अज्ञानस्य निवृत्तिर्नास्ति खलु इत्युक्ते तत्र समाधानम् अग्रे जीवन मुक्ति उपपादनावसरे चतुर्थे परिच्छेदे प्रकरणमस्ति, तत् करिष्यते। तत्र प्रतिबन्धकम् अस्ति इति कृत्वा अज्ञानस्य निवृत्तिर्न जाता इति एतावत् चिन्तनीयम्। प्रतिबन्धकम् अस्ति इति कृत्वा दण्डेन घटो न उत्पादितः इत्येतावता दण्डः घटस्य कारणं न इति न वक्तव्यम्।
दण्डः घटस्य कारणं, दण्डः अस्ति, चक्रमस्ति, सर्वमस्ति, किन्तु प्रतिबन्धकवशात् घटो न उत्पन्नः, तर्हि दण्डे घटकारणता नास्ति इति न। तद्वत् प्रकृतेऽपि जीवन्मुक्तौ च प्रारब्धकर्म प्रतिबन्धनेन बन्धनाशविलम्बः इत्यादि सर्वम् उपरिष्टात् उपपादयिष्यते। अनन्तरम् इतोपि एकः अंशः अस्ति, समयः अस्ति 5 मिनिट्स् मध्ये समापनीयं, समाप्यते। तत्र विवरणकारैः एका युक्तिरुक्ता अस्ति। विवरणे विस्तरेण उक्तमस्ति, एतैस्तु केवलं स्मार्यते। सत्यस्य ज्ञाननिवर्त्यत्वं भवतु इति तत्र विवरणेऽपि क्वचित् प्रसङ्गे, कः प्रसङ्गः इति मयापि न सम्यक् ज्ञायते। विवरणे आदौ एव प्रायः प्रथमे वर्णके एव अस्ति, सत्यस्य ज्ञाननिवर्त्यत्वं स्वीक्रियते चेत् कः दोषः इति तत्र प्रश्नः। विवरणकारैः तत्र विकल्प्य दूषणं कृतं। ज्ञानेन सत्यं निवर्तते इति भवता उच्यते। तदहं पृच्छामि, किम् आश्रयगतं सत्यं किञ्चित् निवर्तते वा, विषयगतं सत्यं किञ्चित् निवर्तते वा, उभयगतं सत्यं किञ्चित् निवर्तते वा? ज्ञानेन सत्यस्य निवृत्तिः इत्युक्ते विषयगतं किञ्चित् निवर्तते वा, आश्रयगतं किञ्चित् निवर्तते वा, उभयसम्बन्धि किञ्चित् निवर्तते वा इत्यादि विकल्पं कृत्वा तत्र सर्वं खण्डयित्वा समाधानमुक्तं। ज्ञानेन तावत् मिथ्याभूतम् अज्ञानमेव निवर्तते, अज्ञानं निवृत्तमिति कृत्वा तत् प्रयुक्तं सर्वमपि निवर्तते इति तत्र समाधानमस्ति। किञ्चित् निरूपयामि। रूपी घटः इति ज्ञानम् उत्पन्नम्। अनेन ज्ञानेन घटगतः रसादिः निवर्तते वा? सत्यं विषयगतं सत्यं निवर्तते वा? न निवर्तते। रूपी घटः इति ज्ञानम् उत्पन्नम्। अनेन ज्ञानेन किं निवर्तते? विषयगतं किमपि निवर्तते वा इत्युक्ते घटे विद्यमानः रसादिः निवर्तते वा? न निवर्तते। अस्तु, आत्मगतम्, आत्मनि समवायसम्बन्धेन ज्ञानम् उत्पद्यते इति स्वीकृत्य, अथवा अन्तःकरणे तादात्म्यसम्बन्धेन ज्ञानम् उत्पद्यते इति स्वीकृत्य चर्चा कर्तव्या। आश्रयगतं किमपि निवर्तते वा? घटज्ञानम् उत्पन्नम्, इदानीम् आत्मनि विद्यमानस्य धर्मस्य, सत्यस्य धर्मस्य निवृत्तिर्भवति वा? न भवति। अस्तु, उभयसम्बन्धी किञ्चित् निवर्तते वा? उभयसम्बन्धी इत्युक्ते किं स्यात्? मनस्संयोगः, सन्निकर्षादिकं उभयसम्बन्धी वर्तते। विषयेऽपि सम्बद्धः, आत्मनि अपि सम्बद्धः इत्युक्ते मनस्संयोगः स्यात्, सन्निकर्षादिः। तो उभयसम्बन्धी सन्निकर्षादिकं किमपि निवर्तते वा? तदपि न निवर्तते। तर्हि ज्ञानेन किं निवर्तते? मिथ्याभूतम् अज्ञानमेव निवर्तते, अज्ञानप्रयुक्तं च निवर्तते इति विस्तरेण विवरणे उपपादितमस्ति। अतः आकरे एव सः अंशः द्रष्टव्यः इति सिद्धिकाराः वदन्ति। सत्यस्य ज्ञाननिवर्त्यत्वे तु आश्रय विषय उभय संबंधित्वादिना अतिप्रसंगः विवरणकारैः वर्णितो वर्तते। तर्हि अतिप्रसंगो वर्णितः इत्युक्ते विवरणकाराणाम् आशयः कः? सत्यस्य निवृत्तिर्न भवति, मिथ्याभूतस्य निवृत्तिर्भवति इति विवरणकाराणाम् आशयः। तस्मात् अधिष्ठानज्ञानत्वेन ज्ञाननिवर्त्यत्वं मिथ्यात्वे प्रमाणम् इति अद्वैतसिद्धौ ज्ञाननिवर्त्यत्वान्यथानुपपत्तिः अर्थापत्तिप्रमाणम् अपि तत्र जगन्मिथ्यात्वे प्रमाणम् इति उच्यते। गतकक्षायाम् एकः प्रश्नः आसीत्, तस्य समाधानं वदामि। बृहदारण्यकभाष्ये तावत् प्रागभावः प्रध्वंसाभावः इत्येतेषाम् अनङ्गीकारः भाष्यकारैः कृतः। इत्युक्ते भाष्यकारैः एते सर्वेपि अभावाः नाङ्गीकृताः, तर्हि कथं तान् अभावान् आदाय अस्माभिः प्रक्रिया वक्तुं शक्यते इति कश्चित् प्रश्नः आसीत्। तत्र एवं मया उत्तरं चिन्त्यते। सिद्धेः प्रथमे भागे एव समयबन्धादिः तत्र मध्यस्थेन कर्तव्यः इति एकः विचारः अस्ति। समयबन्धादिवत् विप्रतिपत्तिः अपि मध्यस्थेन आदौ वक्तव्या एव इति तत्र उक्तं किल। तत्र समयबन्धो नाम कः? नियमबन्धः इति आशयः। मध्यस्थेन तावत् जल्पकथायाः वादकथायाः वा नियमाः प्रथमतः प्रदर्शनीयाः, अग्रे अव्यवस्था मास्तु इति कृत्वा तेषु एकः नियमः अस्ति यत् सर्वतन्त्रसिद्धाः प्रमेयाः स्वीकर्तव्याः तत्र कथावसरे। तर्हि सर्वैः यदि व्यवहारार्थं चत्वारः अभावाः स्वीकृताः सन्ति, तर्हि अस्माभिरपि युक्त्युपपादनाय स्वपक्षस्थापन परपक्ष निराकरणाभ्याम् उपपादनं कर्तव्यं चेत् तार्किकाणां मध्यस्थानां ये सिद्धाः पदार्थाः तेषाम् उपादानं स्वीकारः कर्तव्यः एव। तत्र परिभाषायाम् अनुपलब्धि परिच्छेदे तत्र अनुपलब्धि प्रमाणं निरूप्य चतुर्विधः अभावो निरूपितः।
अन्ते एकं वाक्यमस्ति तत्र टीकायां संगतिरुक्ता कैश्चित् वेदान्तिभिः प्रागभावः नाङ्गीक्रियते तान् प्रति आह किमाह इत्युक्ते अत एव विवरणाचार्यैः अविद्यानुमाने स्वप्रागभाव व्यतिरिक्तत्व इति विशेषणं दत्तं भवन्तः अनन्तरं गत्वा अविद्यायाः भावरूपत्वं बोधयितुं विवरणाचार्यैः एकम् अनुमानं प्रणीतं वर्तते सिद्धौ अपि तत् प्रकरणं वर्तते तदनुमानं पश्यन्तु स्वप्रागभाव व्यतिरिक्तत्वम् इति विशेषणं दत्तं यदि प्रागभावः नाङ्गीक्रियेत तर्हि प्रागभावे व्यभिचारवारणार्थं तद् विशेषणं किमर्थम् एवमेव चित्सुखाचार्यैः अविद्यालक्षणे भावत्वम् इति विशेषणं च संगच्छते इति तत्र अग्रिमं प्रकरणम् अस्माभिः सिद्धौ यद् द्रष्टव्यमस्ति इदानीं ज्ञाननिवर्त्यत्वान्यथानुपपत्तिप्रकरणं समाप्तम् अग्रिमं प्रकरणम् अस्माभिः अविद्यालक्षणमेव चिन्तनीयम् तत्र चित्सुखाचार्यैरुक्तम् अविद्यालक्षणम् उपजीव्यैव विचारारम्भः वर्तते तत्र भावत्वम् इति विशेषणं किमर्थं प्रागभावे अतिव्याप्तिवारणार्थम् इति अस्ति स्पष्टं तर्हि व्यवहारावसरे इमे सर्वेपि अभावाः अङ्गीक्रियन्ते भगवत्पादैः यदि उक्तम् अभावाः नाङ्गीक्रियन्ते तर्हि तस्य कोऽर्थः पारमार्थिकत्वं तेषु पारमार्थिकाः एतावन्तः अभावाः सन्ति इति नाङ्गीक्रियते इति व्याख्यानं कर्तव्यम् इति मम भाति अन्यः अपि कोऽपि प्रश्नः अस्ति चेत् प्रष्टुं शक्यते अन्यथा तु समयः जातः वर्तते एकः प्रश्नः अस्ति आचार्य धन्यवादः इस प्रश्न के लिए अन्यः प्रश्नः अस्ति यत् ज्ञान निवर्त्यता अवच्छेदकम् अस्माभिः अज्ञान कल्पितत्वम् अंगीकृतम् अत्र यदि वयम् अज्ञानत्वं मात्र यदि निवर्त्यता अवच्छेदकम् अंगीक्रियते अस्माभिः तस्मिन् अपि मया कोऽपि दोषः न दृश्यते कोऽपि दोषो नास्ति अज्ञानत्वम् अज्ञानेऽपि भवति अज्ञानकल्पितेऽपि भवति इति आशयः खलु सम्यक् कोऽपि क्लेशो नास्ति यतोहि अज्ञानकल्पितयोः तादात्म्यं सम्बन्धः अज्ञानं तु एतेषां सर्वेषां परिणाम्युपादानकारणं खलु तादात्म्यसम्बन्धो वर्तते इति कृत्वा कोऽपि क्लेशो नास्ति सम्यक् एव तर्हि बालबोधिन्याम् एकः प्रसङ्गः अस्ति तत्र just 1 minute I will अत्र बालबोधिनिकाराः वदन्ति मिथ्यात्वं विना अपि अज्ञानत्वात् एव अज्ञानस्य ज्ञाननिवर्त्यत्वात् अज्ञाने अज्ञानत्वम् अस्ति मिथ्यात्वं विना अपि अज्ञानत्वात् एव तस्य ज्ञाननिवर्त्यत्वं भवितुम् अर्हति विरोधो हि निवर्त्य निवर्तकयोः अपेक्ष्यते न तु निवर्त्यस्य मिथ्यात्वं तर्हि यदि वयं केवलं अज्ञानत्वं निवर्त्यता अवच्छेदकं स्वीकुर्मः तर्हि मिथ्यात्वं कथम् अस्माभिः एवम् अहं पश्यामि बालबोधिनीं पश्यामि इदं तु मया न दृष्टं मिथ्यात्वं विनापि शक्यते इति पेज् नम्बर् किमस्ति 1012 पश्यामि अवश्यम् अधुना तर्हि समापयामः अन्यः कोऽपि प्रश्नः अस्ति वा नास्ति आचार्य अस्तु मायाकल्पितमात्रतामहंसाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकदानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।